अथ पंच नवती तमम सूक्त प्रथम पिचानवा सूक्त आरंभ प्रथमो मंत्र ओम द्वे विरूपे चरतः स्वर्थे अन्यान्या वत्समुपधापयेते हरिरन्यस्याम भवति स्वधावान् शुक्रो अन्यस्याम ददृशे सुवर्चा। द्वितीयो मंत्र ओम दशे मम त्वष्टुर्जनयन्त गर्भ मतन्द्रासो युवतयो विभृत्राम तिग्मानीकम् स्वयशसं जनेषु विरोचमानम् परिषीम् नयन्ति। द्वितीयो मंत्र ओम त्रीणि जाना परिभूषन्त्यस्य समुद्र एकं दिव्येकमप्सु पूर्वा मनु प्रदिशं पार्थिवानां ऋतून् प्रशासद विदधावनुष्ठो। चतुर्थो मंत्र ओम क इमं वो निन्यमाचिकेत वत्सो मातृर्जनयत स्वधाभिः बह्वीनां गर्भो अपसामुपस्थान् महान् कविर्निश्चरति स्वधावान्। पंचमो मंत्र ओम आविष्टो वर्धते चारुरासु जिह्वानामूर्ध्वः स्वयशा उपस्थे उभे त्वष्टुर्बिभ्यतुर्जायमानात् प्रतीचि सिंहम् प्रतिजोषयेते। षष्ठो मंत्र ओम उभे भद्रे जोषयेते न मेने गावो न वाश्रा उपतस्थुरे वै स दक्षाणाम् दक्षपतिर्बभूवाञ्जन्तियम् दक्षिणतो हविर्भिः। सप्तमो मंत्र ओम उद्यं यमीति सवितेव बाहु उभे सिचौ यतते भीमरीजन् उच्छुक्रमत्कमजते सिमस्मान् नवा मातृभ्यो वसना जहाति। अष्टमो मंत्र ओम त्वेषं रूपं कृणुत उत्तरं यत् संप्रीचानः सदने गोभिरद्भिः कविर्बुध्नं परिमर्मृज्यते धीः सा देवता समितिर्बभूव। नवमो मंत्र ओम उरुते द्रयः पर्येति बुध्नं विरोचमानं महिषस्य धाम विश्वेभिरग्ने स्वयशोभिरिद्धो दब्धेभिः पायुभिः पाह्यस्मान्। दशमो मंत्र ओम धनवन् श्रोतः कृणुते गातुमूर्मिम् शुक्रैरूर्मिभिरभिनक्षतीक्षाम् विश्वासनानि जठरेषु धत्तेऽन्तर्नवासु चरति प्रसूषु। ग्यारहवां मंत्र ओम एवानो अग्ने समिधा बुधानो रेवत पावक श्रव से विभाहि तन्नो मित्रो वरुणो मामहंता मदिति सिंधो पृथिवी उतद्यौ। इति प्रथमे मंडले पंच नवतितमं सूक्तं अथ षण्णवतितमं सूक्तं। पहले मंडल का 95 वाला सूक्त समाप्त 96 सूक्त आरंभ। प्रथमो मंत्र ओम सप्रत्नथा सहसा जायमान सद्यः काव्यानि बलधत्त विश्वा आपश्च मित्रं धृषणा च साधन देवा अग्निं धारयन्द्र विनोदाम्। द्वितीयो मंत्र ओम सपूर्वया निविदा कव्यतायो रिमाः प्रजा अजनयन् मनूनाम् विवस्वता चक्षसाद्यामपश्च देवा अग्निम्
धारयन् द्रविदोतम् तृतीयो मन्त्रः ओम् तमीळत प्रथमम् यज्ञसाधम् विष आदिराहुतम् रेजसानाम् ऊर्जः पुत्रम् भरतम् श्रीप्रदानुम् देवा अग्निम् धारयन् द्रविणोदाम् चतुर्थो मन्त्रः ओम् समातरिष्वा पुरुवार पुष्टिर् विदद् गातुम् तनयाय स्वर्वित् विषाम् गोपा जनिता रोदस्योर्देवा अग्निम् धारयन् द्रविणोदाम् पञ्चमो मन्त्रः ॐ नक्तोषासा वर्णमामेज्ञाने धापयेते शिशुमेकम् समीची द्यावाक्षामा रुक्मो अन्तर्विभाति देवा अग्निम् धारयन् द्रविणोदाम् षष्ठो मन्त्रः ॐ रायो बुध्नः सङ्गमनो वसूनाम् यज्ञस्य केतुर्मन्म साधनो वेः अमृतत्वम् रक्षमाणा स एनम् देवा अग्निम् धारयन् द्रविणोदाम् सप्तमो मन्त्रः ॐ नू च पुरा च सदनम् रयीणाम् जातस्य च जायमानस्य च क्षाम् सतश्च गोपाम् भवतश्च भूरेर्देवा अग्निम् धारयन् द्रविणोदाम् अष्टमो मन्त्रः ॐ द्रविणोदा द्रविणसस्तुरस्य द्रविणोदा सनरस्य प्रयंसत् द्रविणोदा वीरवतीमिषाम्नो द्रविणोदा रासते दीर्घमायोः नवमो मन्त्रः ॐ एवानो अग्ने समिधा वृधानो रेवत्पावकश्रवसे विभाहि तन्नो मित्रो वरुणो मामहन्ता वदितिः सिन्धो पृथिवी उत द्यौ इति प्रथमे मण्डले षण्णवतितमम् सूक्तम् अथ सप्तनवतितमम् सूक्तम् पहले मंडल का 96वां सूक्त समाप्त अब 97वां सूक्त आरंभ प्रथमो मंत्रः ओम अपनः शोषु च दघ मग्नेषु शोक्ध्यारयिम् अपनः शोषु च दघम् द्वितीयो मंत्रः ओम सुक्षेत्रिया सुगातुया वसूया च यजामहे अपनः शोषु च दघम् तृतीयो मन्त्रः ॐ प्रयद्भन्द्युष्ठ एषाम् प्रास्माकाशश्च सूरयः अपनः शोषु च दघम् चतुर्थो मन्त्रः ॐ प्रयत्ते अग्ने सूरयो जाये महि प्रते वयम् अपनः शोषु च दघम् पञ्चमो मन्त्रः ॐ प्रयदग्नेः सहस्वतो विश्वतो यन्ति भानवः अपनः शोषु च दघम् षष्ठो मन्त्रः ॐ त्वम् हि विश्वतो मुख विश्वतः परिभूरसि अपनः शोषु च दघम् सप्तमो मन्त्रः ॐ द्विषो नो विश्वतो मुखातिनावेव पारय अपनः शोषु च दघम् अष्टमो मन्त्रः ॐ सनः सिन्धुमिव नावयाति परुषा स्वस्तये अपनः शोषु च दघम् इति प्रथमे मण्डले सप्तनवतितमम् सूक्तम् समाप्तम्
अथ अष्टनवतितमं सूक्तं, पहले मंडल का 97वां सूक्त समाप्त, 98वां सूक्त आरंभ। प्रथमो मंत्रः ओम वैश्वानरस्य सुमतौ स्याम राजा हिकं भुवनानामभिश्री इतो जातो विश्वमिदं विचष्टे वैश्वानरो यतते सूर्येण। द्वितीयो मंत्र ओम पृष्टो दिवि पृष्टो अग्निः पृथिव्यां पृष्टो विश्वा ओषधीराविवेश वैश्वानरः सहसा पृष्टो अग्निः स नो दिवा सरिषः पातु नक्तम्। तृतीयो मंत्रः ओम वैश्वानर तव तत्सत्यमस्त्वस्मान् रायो मघवानः सचन्ताम् तन्नो मित्रो वरुणो मामहन्ता मदितेः सिन्धोः पृथिवी उतद्यौः। इति प्रथमे मण्डले अष्टनवतितमं सूक्तम्, अथ नवनवतितमं सूक्तम्। प्रथम मंडल का 98वां सूक्त समाप्त, 99वां मंत्र सूक्त आरंभ। प्रथमो मंत्र ओम जात वेद से सुनवाम सोम मराती यतो निदहाति वेद सनः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुम् दुरितात्यग्निः। इति प्रथमे मण्डले नवनतितमं सूक्तम्, अथ शततमं सूक्तम्। प्रथम मण्डल का 99वां सूक्त समाप्त, 100वां सूक्त आरंभ। प्रथमो मंत्रः ओम सयो वृषा वृष्णेभिः समोका महो दिवः पृथिव्याश्च सम्राट् सती नस्त्वा हव्यो भरेषु मरुत्वान्नो भवत्विन्द्र ऊती। द्वितीयो मंत्रः ओम यस्यानाप्तः सूर्यस्येव व्यामो भरे भरे वृत्रः सुष्मो अस्ति वृषन्तमः सखिभिः स्वेभिरेवैर्मरुत्वान्नो भवत्विन्द्र ऊती। तृतीयो मंत्रः ओम दिवो न यस्य रेतसो दुघानः पन्थासो यन्ति शवसा परीताः तरद्वेषः सासहि पंसेभिर्मरुत्वान्नो भवत्विन्द्र ऊती। चतुर्थो मंत्रः ओम सो अंगिरो भिरंगिरस्तमो भूद वृषा वृषभिः सखिभिः सखासन ऋग्मिभिर् ऋग्मी गातुभिर्ज्येष्ठो मरुत्वान्नो भवत्विन्द्र ऊती। पंचमो मंत्रः ओम ससूनुभिर्न रुद्रेभिर्रिभ्वा निषाह्ये सा सह्वा अमित्रान् सनीलेभिः श्रवस्यानि तूर्वन् मरुत्वान्नो भवत्विन्द्र ऊती। षष्ठो मन्त्रः ओम समन्युमिः समदनस्य कर्तास्माकेभिर्नृभिः सूर्यं सनत् अस्मिन्नहं सत्पतिः पुरोहूतो मरुत्वान्नो भवत्विन्द्र ऊती। सप्तमो मन्त्रः ओम तमूतयो रणयैच्छूरसातौ तं क्षेमस्य क्षितयः कृण्व तत्राम् स विश्वस्य कारुणस्येष एको मरुत्वान्नो भवत्विन्द्र ऊती। अष्टमो मन्त्रः ओम तमप्सन्त शवस उत्सवेषु
नरो नरमवसेतम् धनाय सो अंधे चित्तमसि ज्योतिर्विदन् मरुत्वान्नो भवत्विन्द्र ऊती। नवमो मंत्र ओम स सव्येन यमति ब्राधतश्चित् सदक्षिणे संग्रिभीता कृतानि सकीर्णाचित् सनिता धनानि मरुत्वान्नो भवत्विन्द्र ऊती। दशमो मंत्र ओम सग्रामेभिः सनिता सरथेभिर्विदे विश्वाभिः कृष्टिभिर्न्वद्य सपंस्येभिरभिभूरशस्तिर्मरुत्वान्नो भवत्विन्द्र ऊती। यरम मंत्र ओम सजामिभिर्यत् समजातिमिह्रे जामिभिर्वा पुरुहूत एवैः अपान्तो कस्य तनयस्य जेषे मरुत्वान्नो भवत्विन्द्र ऊती। बारहवा मंत्र ओम स वज्रभृद् दस्युहा भीम उग्रः सहस्रचेताः शतनीथ रिभ्वा चम्रीषो न शवसा पाञ्च जन्यो मरुत्वान्नो भवत्विन्द्र ऊती। त्रयोदशो मंत्र ओम तस्य वज्रः क्रंदति स्मत्स्वर्षा दिवो न त्वेषो रवथः शिमीवान् तं सचन्ते सनयस्तं धनानि मरुत्वान्नो भवत्विन्द्र ऊती। चौदवा मंत्र ओम यस्याजस्रं शवसा मानमुक्तं परिभुजद् रोदसी विश्वतः सीम सपारिषत् क्रतुभिर्मन्दसानो मरुत्वान्नो भवत्विन्द्र ऊती। पंद्रहवा मंत्र ओम न यस्य देवा देवता नमर्ता आपश्चन शवसो अन्तमापोः स प्ररिक्वा त्वक्षसाक्ष्मो दिवश्च मरुत्वान्नो भवत्विन्द्र ऊती। सोलहवा मंत्र ओम रोहिच्छा वासुमदंशुर्ललामीर्जुक्षाराय रिद्राश्वस्य वृषण्वन्तं बिभ्रति धूर्षुरथं मन्द्राचिकेतनाहुषेषु विक्षु। सत्रहवा मंत्र ओम एतत्यत्त इन्द्रवृष्ण उक्तं वार्षा गिरा अभिगृणन्ति राधः रुद्राश्वः प्रष्टिभिरम्बरीष सह देवो भयमानः सुराधाः। अठारवा मंत्र ओम दस्युमि छिम्योश्च पुरोहूत एवैर्हत्वा पृथिव्यां शर्वाणि बर्हीत सनत्क्षेत्रं सखिभिश्वित्येभि सनत्सूर्यं सनदपः सुवज्रः। उन्नीसवा मंत्र ओम विश्वाहेन्द्रो अधिवक्ता नो अस्त्वा परिहृता सनुयाम वाजम् तन्नो मित्रो वरुणो मामहंता मदितेः सिन्धो पृथिवी उतद्यौ। इति प्रथमे मंडले शततमं सूक्तम् अथ एकाधिकं शततमं सूक्तम्। पहले मंडल का सोवां सूक्त समाप्त। एक सौ मंडले एकाधिकम शततमम सूक्तम पहले मंडल का 101वां सूक्त आरंभ। प्रथमो मंत्र ओम प्रमंदिने पितुमदर्चता वचो यः कृष्ण गर्भा निरहन् ऋजिष्वना
अवस्यवो वृषणम् वज्र दक्षिणम् मरुत्वन्तम् सख्याय हवामहे। द्वितीयो मन्त्रः ॐ यो व्यंसम् जाहृषाणेन मन्युना यः शम्बरम् यो अहम् पिप्रुमव्रताम् इन्द्रो यः शुष्णमशुषम् न्यावृणम् मरुत्वन्तम् सख्याय हवामहे। तृतीयो मन्त्रः ॐ यस्य द्यावा पृथिवी पौंस्यम् महत् यस्य व्रते वरुणो यस्य सूर्यः यस्येन्द्रस्य सिन्धवः सष्टते व्रतम् मरुत्वन्तम् सख्याय हवामहे। चतुर्थो मन्त्रः ॐ यो अश्वानाम् यो गवाम् गोपतिर्वशि य आदितः कर्मणि स्थिरः वेलोऽस्तिदिन्द्रो यो असुन्वतो वधो मरुत्वन्तम् सख्याय हवामहे। पञ्चमो मन्त्रः ॐ यो विश्वस्य जगतः प्राणतस्पतिर्यो ब्रह्मणे प्रथमो गा अविन्दत् इन्द्रो यो दस्युरधरा अवातिरन् मरुत्वन्तम् सख्याय हवामहे। षष्ठो मन्त्रः ॐ यः शूरेभिर्हव्यो यश्च भीरुभिर्यो धावद्भिर्हूयते यश्च जिज्ञुभिः इन्द्रम् यम् विश्वाभुवनाभिसन्दधुर्मरुत्वन्तम् सख्याय हवामहे। सप्तमो मन्त्रः ॐ रुद्राणामेति प्रदिशा विचक्षणो रुद्रेभिर्योषा तनुते पृथुद्रयः इन्द्रम् मनीषा अभ्यर्चति श्रुतम् मरुत्वन्तम् सख्याय हवामहे। अष्टमो मन्त्रः ॐ यद्वा मरुत्वः परमे सधस्थे यद्वा वमे वृजने मादयासे अत आयाह्यध्वरम् नो अच्छा त्वाया हवेष्टक्रिमा सत्यराधः। नवमो मन्त्रः ॐ त्वायेन्द्र सोमम् सुषुमा सुदक्ष त्वाया हविष्टक्रिमा ब्रह्मवाहः अधानियुत्वा सगणो मरुद्भि तस्मिन् यज्ञे बर्हिषि मादयस्व। दशमो मन्त्रः ॐ मादयस्व हरिभिर्येत इन्द्र वीष्यस्व शिप्ते विसृजस्व धेने आत्वा सुशिप्रहरयो वहन्तो शम् हव्यानि प्रतिनो जुषस्व। ग्यारहवा मन्त्र ॐ मर्त्स्तोत्रस्य वृजनस्य गोपा वयमिन्द्रेण सनुयाम वाजाम् तन्नो मित्रो वरुणो मामहन्ता मदितिः सिन्धुः पृथिवी उतद्यौः। इति प्रथमे मण्डले एकाधिकम् शततमम् सूक्तम् अथ द्व्यधिकम् शततमम् सूक्तम्। पहले मंडल का 101वां सूक्त समाप्त। अब 102 मंत्र आरंभ। प्रथमो मंत्र ओम इमान ते धियम प्रभरे महो मही मस्य स्तोत्रे धिषणा यत्त आनजे तमुत्सवे च प्रसवे च सासहि मिन्द्रम् देवास शवसा मदन्ननु। द्वितीयो मन्त्रः ॐ अस्य श्रवो नद्यः सप्त बिभ्रति द्यावाक्षामा पृथिवी दर्शतम् वपुः अस्मे सूर्या चन्द्रमसाभिचक्षे श्रद्धे
कामिन्द्राचारतो वितर्तुराम। तृतीयो मंत्र ओम तम स्मारथम भगवन् कामसातये जयित्रम यन्ते अनुमदाम संगमे आजान इंद्र मनसा पुरुष्टुत त्वायद्भ्यो भगवै चर्म यच्छन। चतुर्थो मंत्र ओम वयम जयेम त्वया युजावृत अस्माकमं समुदवा भरे भरे अस्मभ्यमिंद्र वारिवः सुगं कृधि प्रशत्रूण भगवन् वृष्ण्यारुज। पंचमो मंत्र ओम नानाहित्वा हवमाना जना इमे धनानां धर्तरवसा विपन्यवः अस्माकं स्मा रथमातिष्ठसातये जयित्रं हीन्द्र बिभृतं मनस्तव। षष्ठो मंत्र ओम गोजिता बाहु अमित क्रतोः सीमा कर्मन् कर्मैच्छतमूतिः खजंकरः अकल्प इन्द्रः प्रतिमानमोजसाथा जना विह्वयन्ते शिशासव। सप्तमो मन्त्रः ओम् उत्तेषतान् मघवन्नुच्च भूयस उत्सहस्राद्दिरिचे कृष्टिषो श्रवः अमात्रम् त्वा धिषणातित्विषे मह्यथा वृत्राणि जिघ्नसे पुरन्दर। अष्टमो मन्त्रः ओम् त्रिविष्टिधातु प्रतिमानमोजसस्तिस्रो भूमिर्नृपते त्रीणि रोचना अतीदम् विश्वम् भुवनम् ववक्षिथा शत्रुरिन्द्र जनुशासनादसी। नवमो मन्त्रः ओम त्वाम देवेषु प्रथमं हवामहे त्वं बभूथ प्रीतनासु सासहि सेमं नः कारुमुपमन्युमुद्भिद विन्द्रः कृणोतु प्रसवे रथं पुरः। दशमो मन्त्रः ओम त्वं जिगेथ नधनारुरोधिथार्भेष्वाजा भगवन् महत्सु च त्वामुग्रमवसे संशिशीमस्यथा न इन्द्र हवनेषु चोदय। ग्यारहवा मन्त्र ओम विश्वाहेन्द्रो अधिवक्ता नो अस्त्वपरिहृता सनुयाम वाजाम तन्नो मित्रो वरुणो मामहंता वदितेः सिन्धो पृथिवी उत द्यौः। इति प्रथमे मण्डले द्व्यधिकम् शततमम् सूक्तम् अथ त्र्यधिकम् शततमम् सूक्तम्। पहले मंडल का 102 मंत्र समाप्त, अब 130 मंत्र आरंभ। प्रथमो मंत्र ओम तत्त इन्द्रियं परमं पराचैतधारयन्त कवयः पुरेदाम् क्षमेतमन्याद्दिव्यन्यदस्य समीपृच्छते समानेव केतुः। द्वितीयो मन्त्रः ओम सधारयत् पृथिवीं पप्रथच्च वज्रेण हत्वा निरपः ससर्ज अहन्नहिमभिनद् रौहिणम् व्यहन् व्यंसम् मघवाशचीभिः। तृतीयो मन्त्रः ओम सजातु भर्माशद्दधान ओजः पुरो विभिन्दन्न चरद्विदासी विद्वान् वज्रिन्दस्य वे हेतिमस्यार्यं सहो वर्धयाद्युम्नमिन्द्र। चतुर्थो मन्त्रः ओम् तदूचुषेमानुषेमायुगानि कीर्तेण्यम् मघवानाम बिभ्रत्
उपप्रयन्दस्युहत्याय वज्री यद्धसून श्रवसे नाम दधे। पंचमो मंत्रः ओम तदस्येदं पश्यता भूरि पुष्टं श्रदिन्द्रस्य धत्तन वीर्याय सगा अविन्दत् सो अविन्ददश्वान् स ओषधीः सोमो अपहसवनानि। षष्ठो मन्त्रः ओम भूरि कर्मणे वृषभाय वृष्णे सत्यसुष्माय सुनवाम सोमाम य आदृत्या परिपन्थी वशूरो यज्वनो विभजन्नेति वेदः। सप्तमो मन्त्रः ओम तदिन्द्र प्रेव वीर्यं चकर्थ यत्स सन्तं वज्रेणा बोधयोहिम् अनुत्वा पत्नीर्हृषितं वयश्च विश्वे देवासो अमदन्ननुत्वा। अष्टमो मन्त्रः ओम शुष्णं पिप्रुं कुयवं वृत्रमिन्द्र यदावधिर्विपुरा शंबरस्य तन्नो मित्रो वरुणो मामहंता मदितिः सिन्धो पृथिवी उत द्यौः। इति प्रथमे मण्डले त्र्यधिकं शततमं सूक्तं समाप्तं। अथ चतुरधिकं शततमं सूक्तं। पहले मण्डल का 130वां सूक्त समाप्त। 104वां सूक्त आरंभ। प्रथमो मन्त्रः ओम यो निष्ट इंद्र निषदे अकारी तमा निषीदस्वानो नार्वा विमुच्चावयो वसायाश्मान दोषावस्तोर्वहीयसः प्रपित्वे। द्वितीयो मन्त्रः ओम ओत्ये नर इंद्र मूतये गुरु नो चेत्तान् सद्यो अध्वनो जगम्यात् देवासो मन्युम् दासस्यष्टमनन् तेन आवक्षन् सुविताय वर्णम्। तृतीयो मन्त्रः ओम् अवत्मना भरते केतवेदा अवत्मना भरते फेनमुदन् क्षीरेण स्नातः कुयवस्य योषे हते ते स्यातां प्रवणे शिफायाः। चतुर्थो मन्त्रः ओम युयोपनाभिरुपरस्यायो प्रपूर्वाभिस्थिरते राष्टिशूरः ऐजसी कुलिशी वीरपत्नी पयो हिन्वाना उदभिर्भरन्ते। पंचमो मन्त्रः ओम प्रतियस्यानीता दर्शिदस्यो रोको नाच्छा सदनं जानति गात अधस्मानो मघवञ्चर्कृता दिन मानो मघेव निशपी परादाः। षष्ठो मन्त्रः ओम सत्वं न इंद्र सूर्ये सो आप्स्वनागास्त्व आभज जीवशंसे मान्तरां भुजमादीरिषो न सद्धितं ते महत इन्द्रियाय। सप्तमो मन्त्रः ओम अधा मन्ये श्रते अस्मा अधायि वृषा चोदस्व महते धनाय मानो अकृते पुरुहूतयो न विन्द्रक्षुद्भ्यो वय आसुतिं दाः। अष्टमो मन्त्रः ओम मानो वधीरिन्द्र मापरादा मानः प्रिया भोजनानि प्रमोषी अण्डा मानो मघवै चक्र निर्भेन् मानः पात्राभेत् सहजानुषाणि। नवमो मन्त्रः
ओ मर्वांगे ही सोम कामम त्वाहु रयम सुतस्तस्य पिबामदाय उरुव्यचा जठर आवृषस्व पितेवन श्रेणु ही हूयमान। इति प्रथमे मंडले चतुराधिकम शततमम सूक्तम अथ पंचाधिकम शततमम सूक्तम। पहले मंडल का 104वां सूक्त समाप्त। अब 105वां सूक्त आरंभ। प्रथमो मंत्रः ओम चंद्रमा अप्सवंतरा सुपर्णो धावते दिवि नवो हिरण्यनेमय पदं विन्दन्ति विद्युतो वित्तं मे अस्य रोदसी। द्वितीयो मंत्रः ओम अर्थमिद्वा उ अर्थिनम् आजाया युवते पतिं त्वयि जाते वृष्ण्यं पय परिदाय रसं दुहे वित्तं मे अस्य रोदसी। तृतीयो मंत्रः ओम मोषु देवा अदहस्व रवपादि दिवस्परि मा सोम्यस्य शंभुव शूने भूम कदाचन वित्तं मे अस्य रोदसी। चतुर्थो मंत्रः ओम यज्ञं पृच्छाम्यवमं सतद्दूतो विवोचति वरितं पूर्व्यं गतं कस्तद्विभर्ति नूतनो वित्तं मे अस्य रोदसी। पंचमो मंत्रः ओम अमीये देवास्थन त्रिश्वारोचने दिवः कद्वरितं कदन्दितं क्व प्रत्नाव आहुतिर्वित्तं मे अस्य रोदसी। षष्ठो मंत्रः ओम कद्वरितस्य धर्णसि कद्वरुणस्य तक्षणाम् कदर्यं नो महस्पथातिक्रामे मदूढ्यो वित्तं मे अस्य रोदसी। सप्तमो मंत्रः ओम अहं सो अस्मि यः पुरा सूते वदामि कानिचित् तं मा व्यन्त्याज्यो वृको न तृष्णजं मृगं वित्तं मे अस्य रोदसी। अष्टमो मंत्रः ओम संवातपंत्यभितः सपत्नीरिव पर्षवः मूषो न शिष्णा व्यदन्ति माध्यः स्तोतारं ते शतक्रतो वित्तं मे अस्य रोदसी। नवमो मंत्रः ओम अमीये सप्तरश्मयस्त तत्रामे नाभिरातता त्रितस्तद्वेदाप्त्यः सजामित्वाय रेभति वित्तं मे अस्य रोदसी। दशमो मंत्रः ओम अमीये पञ्चोक्षणो मध्ये तस्थुर्महो दिवः देवत्रानुप्रवाच्यम् सधीचीनानि वावृतुर्वित्तं मे अस्य रोदसी। ग्यारहवां मंत्र ओम सुपर्णा एत आसते मध्य आरोधने दिवः ते सेधन्ति पथो वृकं तरन्तं यह्वतीरपो वित्तं मे अस्य रोदसी। बारहवां मंत्र ओम नव्यं तदुख्यं हितं देवासह सुप्रवाचनं ऋतामर्षन्ति सिंधव सत्यं तातान सूर्यो वित्तं मे अस्य रोदसी। तेरहवां मंत्र ओम अग्ने तवत्यदुख्यं देवेष्वस्त्याप्यां सनः सत् ओ मनुष्वदा देवान यक्षि विदुष्टरो वित्तं मे अस्य रोदसी।
14वां मंत्र ओम सत्तो होता मनुष्वदा देवा अच्छापि दुष्टरः अग्निर्हव्यासुषोदति देवो देवेषु मेधिरो वित्तं मे अस्य रोदसी। पञ्चदशः मन्त्रः ओम ब्रह्मा कृणोति वरुणो गातु विदं तमीमहे व्योर्णोति हृदा मतिम् नव्यो जायतामृतम् वित्तं मे अस्य रोदसी। 16वां मंत्र ओम असौ यः पन्था आदित्यो दिवि प्रवाच्यं कृतः न स देवा अतिक्रमे तं मर्तासो न पश्यथ वित्तं मे अस्य रोदसी। 17वां मंत्र ओम त्रितः कूपे वहितो देवान् हवत ऊतये तच्छुश्राव बृहस्पति कृण्वन्नं हूरणादुरु वित्तं मे अस्य रोदसी। 18वां मंत्र ओम अरुणो मा सकृद्वृकः पथायन्तं ददर्श हि उज्जिहीते निचाय्या तष्टेव पृष्ट्या मयी वित्तं मे अस्य रोदसी। 19वां मंत्र ओम एनांगूषेण वयमिन्द्रवन्तो भिष्याम वृजने सर्ववीराः तन्नो मित्रो वरुणो मामहन्ता वदितिः सिन्धो पृथिवी उत द्यौः। इति प्रथमे मण्डले पञ्चाधिकं शततमं सूक्तम् अथ षडधिकं सप्ततमं सूक्तम्। पहले मंडल का 105वां सूक्त समाप्त, 106वां सूक्त आरंभ। प्रथमो मंत्र ओम इंद्रम मित्रम वारुणम अग्निमूतये मारुतं शर्धो अदितिं हवामहे रथं न दुर्गाद् वसवः सुदानवो विश्वस्मान्नो अंहासो निष्पिपर्तन। द्वितीयो मंत्रः ओम त आदित्या आगता सर्वतातये भूत देवा वृत्रतुर्येषु शंभुवः रथं न दुर्गाद् वसवः सुदानवो विश्वस्मान्नो अंहासो निष्पिपर्तन। तृतीयो मंत्रः ओम अवन्तु नः पितरः सुप्रवाचना उत देवी देव पुत्रे रिता वृधा रथं न दुर्गाद् वसवः सुदानवो विश्वस्मान्नो अंहसो निष्पिपर्तन। चतुर्थो मंत्रः ओम नराशं संवाजिनं वाजयन्निह क्षयद्वीरं पूषणं सुम्नैरीमहे रथं न दुर्गाद् वसवः सुदानवो विश्वस्मान्नो अंहसो निष्पिपर्तन। पञ्चमो मन्त्रः ओम बृहस्पते सदमिन्नः सुगं कृधि संयोर्यत्ते मनुर्हितं तदीमहे रथं न दुर्गाद् वसवः सुदानवो विश्वस्मान्नो अंहसो निष्पिपर्तन। षष्ठो मन्त्रः ओम इन्द्रं कुत्सो वृत्रहणं शतीपतिं काटे निबाह्ल ऋषिरवदूतये द्रथं न दुर्गाद् वसवः सुदानवो विश्वस्मान्नो अंहसो निष्पिपर्तन। सप्तमो मन्त्रः ओम देवैर्नो देव्यदितिर्निपातु देवस्त्राता त्रायतामप्रयुच्छन् तन्नो मित्रो
वारुणो मामहंता मदिते सिंधो पृथिवी उताद्यौः इति प्रथमे मंडले षडधिकं शततमं सूक्तं अथ सप्ताधिकं शततमं सूक्तं। पहले मंडल का 106वां सूक्त समाप्त, अब 107वां सूक्त आरंभ। प्रथमो मंत्रः ओम यज्ञो देवानां प्रत्येति सुमन मादित्यासो भवता मृळयन्तः आवोर्वाची सुमतिर्ववृत्या दंहोषिद्या वरिवो वितरासत्। द्वितीयो मंत्रः ओम उपनो देवा अवसागमन्त्वं गिरसाम सामभिस्तूयमानाः इंद्र इंद्रियैर्मरुतो मरुद्भिरादित्यैर्नो आदितिः शर्मयं सत्। तृतीयो मंत्रः ओम तन्न इंद्रस्तद्वरुणस्तदग्निस्तदर्यमा तत्सविता च नोधात् तन्नो मित्रो वरुणो मामहंता मदितिः सिंधो पृथिवी उतद्यौ इति प्रथमे मंडले सप्ताधिकं शततमं सूक्तं अथ अष्टाधिकं शततमं सूक्तं। पहले मंडल का 107वां सूक्त समाप्त, अब 108वां सूक्त आरंभ। प्रथमो मंत्रः ओम य इंद्राग्नि चित्रतमो रथो वा माभि विश्वानि भुवनानि चष्टे तेनायातं सारथं तस्तिवांसाथा सोमस्य पिबतं सुतस्य। द्वितीयो मंत्रः ओम यावदिदं भुवनं विश्वमस्त्युरुव्यचा वरिमता गभीरं तावा अयं पातवे सोमो अस्त्वरमिन्द्राग्नि मनसे युवभ्याम्। तृतीयो मंत्रः ओम चक्राथे हि सद्यं नाम भद्रं सद्रीचीना वृत्रहणा उतस्थः ताविन्द्राग्नि सद्यै चानिषद्या वृष्णः सोमस्य वृषणा वृषेथाम्। चतुर्थो मंत्रः ओम समिद्धेष्वग्निश्वान जाना यतस्रुचा बर्हिरोतिस्तिराणा तीव्रैः सोमैः परिषिक्तेभिरर्वागेन्द्राग्नि सौमनसाय यातम्। पंचमो मंत्रः ओम यानीन्द्राग्नि चक्रथुर्वीर्याणि यानि रूपाण्युत वृष्ण्यानि यावां प्रत्नानि सख्या शिवानि तेभि सोमस्य पिबतं सुतस्य। षष्ठो मंत्रः ओम यदब्रवं प्रथमं वां वृणानो यं सोमो असुरैर्नो विहव्यः ताम सत्यां श्रद्धामभ्याहियात मथा सोमस्य पिबतं सुतस्य। सप्तमो मंत्रः ओम यदिन्द्राग्नि मदथः स्वे दुरोणे यद्ब्रह्मणि राजनिवायजत्र अतः परिवृषणा वाहियात मथा सोमस्य पिबतं सुतस्य। अष्टमो मंत्रः ओम यदिन्द्राग्नि यदुषु तुर्वशेषु यद्रुह्योष्वनुषो पूरुषु स्थः अतः परि वृषणा वाहियात मथा सोमस्य पिबतं सुतस्य। नवमो मंत्रः ओम यदिन्द्राग्नि अवमस्याम् पृथिव्याम् मध्यमस्याम् परमस्यामुतस्थः अतः परि वृषणा वाहियात मथा सोमस्य पिबतं सुतस्य।
दशमो मंत्र ओम यदिंद्राग्नि परमस्याम पृथिव्याम मध्यमस्यामवमस्यामुत स्थ अतः परिवृषणा वाहियात मथा सोमस्य पिबतम सुतस्य। ग्यारहवा मंत्र ओम यदिंद्राग्नि दिविष्ठो यत् पृथिव्याम यत् पर्वते षोषधीष्वप्सु अतः परिवृषणा वाहियात मथा सोमस्य पिबतम सुतस्य। बारहवा मंत्र ओम यदिंद्राग्नि उदिता सूर्यस्य मध्ये दिवः स्वधया मादयेथे अतः परिवृषणा वाहियात मथा सोमस्य पिबतम सुतस्य। तेरहवा मंत्र ओम एवेन्द्राग्नि पपिवांसा सुतस्य विश्वास्मभ्यं संजयतं दनानि तन्नो मित्रो वरुणो मामहंता मदितिः सिंधो पृथिवी उत द्यौः। इति प्रथमे मंडले अष्टाधिकं शततमं सूक्तं अथ नवाधिकं शततमं सूक्तं। पहले मंडल का 108वां सूक्त समाप्त। अब 109वां सूक्त आरंभ। प्रथमो मंत्रः ओम विह्यख्यम मनसा वस्य इच्छन्निन्द्राग्नि जास उतवास जातान नान्यायुवत् प्रमतिरस्ति मह्यम् सवाम धीयम् वाजयन्ति मतक्षम्। द्वितीयो मंत्रः ओम अश्रवम् हि भूरि दावत्तरावाम् विजामातुरुतवा घास्यालात् अथा सोमस्य प्रयति युवभ्या मिन्द्राग्नि स्तोमम् जनयामि नव्यम्। तृतीयो मंत्रः ओम माच्छेद्मरश्मीरिति नाधमानः पितॄणां शक्तिरनु यच्छमानाः इन्द्राग्निभ्यां कं वृषणो मदन्ति ताह्यद्रीधिषणाया उपस्थे। चतुर्थो मंत्रः ओम युवाभ्यां देवी धिषणा मदायेन्द्राग्नि सोममुषति सुनोति तावश्वेना भद्रहस्ता सुपाणि आधावतम् मधुना प्रिंतमप्सो। पंचमो मंत्रः ओम युवामिन्द्राग्नि वसुनो विभागे तवस्तमा सुश्रुवा वृत्रहत्ये तावा सद्या बर्हिषे यज्ञे अस्मिन् प्रचर्षणि मादयेताम् सुतस्य। षष्ठो मंत्रः ओम प्रचर्षणिभ्यः प्रेतनाः वेषु प्रपृथिव्यारिरिचाथे दिवश्च प्रसिन्धुभ्यः प्रगिरिभ्यो महित्वा प्रेन्द्राग्नि विश्वा भुवनात्यन्या। सप्तमो मंत्रः ओम आभरतम् शिक्षतम् वज्रबाहु अस्मा इन्द्राग्नि अवतम् शचीभिः इमे नुते रश्मयः सूर्यस्य येभिः सपित्वम् पितरो न आसन्। अष्टमो मंत्रः ओम पुरंदरा शिक्षतम् वज्रहस्तास्मा इन्द्राग्नि अवतम् भरेषु तन्नो मित्रो वरुणो मामहंता मदितिः सिंधु पृथिवी उत द्यौः। इति प्रथमे मंडले नवाधिकम् शततमम् सूक्तम् अथ दशाधिकम् शततमम् सूक्तम्। पहले मंडल का 109वां सूक्त समाप्त। 110वां सूक्त आरंभ। प्रथमो मंत्रः
ओम ततम मे अपस्तदुतायते पुनः स्वादिष्ठाधीति रुचथायशस्यते अयम् समुद्र इह विश्वदेव्यः स्वाहा कृतस्य समुतृप्नुतरि भवः। द्वितीयो मन्त्रः ओम् आभोगयम् प्रयदिच्छन्त ऐतना पाकाः प्रैचो मम केचिदापयः सौधन्वनाशश्चरितस्य भूमना गच्छत सवितुर्दाशुषो गृहम्। तृतीयो मन्त्रः ॐ तत्सविता वो मृतत्वमासुवादगोह्यम् यच्छ्रवयन्त ऐतन त्यम् चिच्चमसमसुरस्य भक्षण मेकम् सन्तमकृणुता चतुर्वयम्। चतुर्थो मन्त्रः ॐ विष्णीशमीतरणित्वेन वागतो मर्तासः सन्तो अमृतत्वमानशोः सौधन्वनारिभवः सूरचक्षस संवत्सरे समपृच्छन्तधीतिभिः। पञ्चमो मन्त्रः ॐ क्षेत्रमिव विममुस्तेजनेन एकम् पात्रमृभवो जेहमानम् उपस्तुता उपमम् नाधमाना अमर्त्येषु श्रव इच्छमानाः। षष्ठो मन्त्रः ॐ आमनीषामन्तरिक्षस्य निभ्य सृचेव घृतम् जुहवाम विद्मना तरणित्वा ये पितुरस्य षष्ठिर ऋभवो वाजमरुहन् दिवो रजः। सप्तमो मन्त्रः ॐ रिभुर्न इन्द्रः शवसा नवीयान् रिभुर्वाजेभिर्वसुभिर्वसुर्दधीः युष्माकम् देवा अवसाहनि प्रियेऽभितिष्ठेम पित्सुतीरसुन्वताम्। अष्टमो मन्त्रः ॐ निश्चर्मण ऋभवो गामपिंशत संवत्सेना सृजता मातरम् पुनः सौधन्वनास स्वपस्य या नरो जिव्रीयुवान पितरा कृणोतन। नवमो मन्त्रः ॐ वाजेभिर्नो वाजसाता ववेढ्रिर्भुमा इन्द्रचित्रमादर्शिराधः तन्नो मित्रो वरुणो मामहन्त मदितिः सिन्धु पृथिवी उत द्यौः। इति प्रथमे मण्डले दशाधिकम् शततमम् सूक्तम्। अथ एकादशाधिकम् शततमम् सूक्तम्। पहले मण्डल का 110वां सूक्त समाप्त। 111वां सूक्त आरंभ। प्रथमो मन्त्रः ॐ तक्षण्डथम् सुवृतम् विद्मनापसस्तक्षण हरि इन्द्रवाहावृषण्वसु तक्षन् पितृभ्यामृभवो युवद्वयस्तक्षन् वत्साय मातरम् स चाभुवम्। द्वितीयो मन्त्र ॐ आनो यज्ञाय तक्षतरिभुमद्वय क्रत्वे दक्षाय सुप्रजावतीमिषाम् यथा क्षयाम सर्ववीरया विषा तन्नः श्रद्धाय धासथास्विन्द्रियम्। तृतीयो मन्त्रः ॐ आतक्षत सातिमस्मभ्यम् ऋभव सातिम् रथाय सातिमर्वते नरः सातिम् नो जैत्रीम् संमहेत विश्वः जामिमजामिम् प्रीतनासु सक्षणिम्। चतुर्थो मन्त्रः ॐ ऋभुक्षणमिन्द्रमाहुव ऊतय ऋभून् वाजान् मरुतः सोमपीतये
उभा मित्रा वरुणा नूनमश्विना तेनो हिन्वन्तु सातये धिये जिषे। पंचमो मंत्र ओम रिभुर्भराय संशिशातु सातिम समर्यजित वाजो अस्मा अविष्टो तन्नो मित्रो वरुणो मामहंता मदिति सिंधो पृथिवी उत द्यौः। इति प्रथमे मंडले एकादशाधिकं शततमं सूक्तम् अथ द्वादशाधिकं शततमं सूक्तम्। पहले मंडल का 111वां सूक्त समाप्त, 112वां सूक्त आरंभ। प्रथमो मंत्र ओम ईळे द्यावा पृथिवी पूर्व चित्तये अग्निम घर्मम सुरुचम यामन निष्टये याभिर्भरे कारमं शाय जिन्वथस ताभिरूषु ऊतिभिरश्विनागतम्। द्वितीयो मंत्र ओम युवोर्दानाय सुभरा असश्चतो रथमातस्थुर वचसं नमन्तवे याभिर्धियो वथः कर्मन् निष्टये ताभिरूषु ऊतिभिरश्विनागतम्। तृतीयो मंत्र ओम युवं तासां दिव्यस्य प्रशासने विषां क्षयथो अमृतस्य मज्मना याभिर्धेनुमस्वं जिन्वतोः पिन्वत् याभिर्धेनुमस्वं पिन्वथो नरा ताभिरूषु ऊतिभिरश्विनागतम्। चतुर्थो मंत्र ओम याभिः परिज्मातनयस्य मज्मना द्विमाता तूर्षु तरणिर्विभूषति याभिस्त्रिमन्तुरभवद्विचक्षणस्ताभिरूषु ऊतिभिरश्विनागतम्। पंचमो मंत्र ओम याभिरेभम् निवृतम् सितमद्भ्य उद्वन्दनमैरयतम् स्वर्दृशे याभिः कण्वम् प्रशिशासन्तमावतम् ताभिरूषु ऊतिभिरश्विनागतम्। षष्ठो मंत्र ओम याभिरंतकं जसमानमारणे भुज्युं याभिरव्यतिभिर्जिजिन्वथो याभिः कर्कन्धुं वय्यञ्च जिन्वथस्ताभिरूषु ऊतिभिरश्विनागतम्। सप्तमो मंत्र ओम याभिः शुचन्तिं धनसां सुशंसदम् तप्तम् घर्ममोम्यावन्तमत्रये याभिः प्रिष्णिगुम् पुरुकुत्समावतम् ताभिरूषु ऊतिभिरश्विनागतम्। अष्टमो मंत्र ओम याभिः शचीभिर्वृषणापरावृजम् प्रान्धम् श्रोणम् चक्षस एतवे कृतः याभिर्वर्तिकाम् ग्रसिता ममुचतम् ताभिरूषु ऊतिभिरश्विनागतम्। नवमो मंत्र ओम याभिः सिन्धुम् मधुमन्तमसश्चतम् वसिष्ठम् याभिरजरावजिन्वतम् याभिः कुत्सम् श्रुतर्यम् नर्यमावतम् ताभिरूषु ऊतिभिरश्विनागतम्। दशमो मंत्र ओम याभिर्विश्पलां धनसामथर्व्यं सहस्रमीळ आजावजिन्वतम् याभिर्वशमश्व्यं प्रेणिमावतम् ताभिरूषु ऊतिभिरश्विनागतम्। ग्यारहवा मंत्र ओम याभिः सुदानु औषिजाय वणिजे दीर्घश्रवसे मधुकोशो अक्षरत् कक्षीवन्तम् स्तोतारम् याभिरावतम् ताभिरूषु
ऊतिभिरश्विनागतम्। बारहवां मंत्र ओम याभिरसाम क्षोदशोदनाः पिपिन्वथु रणश्वम् याभिरथमावतम् जिषे याभिस्त्रिशोक उस्रिया उदाजत ताभिरूषु ऊतिभिरश्विनागतम्। तेरहवां मंत्र ओम याभिः सूर्यम् परियाथः परावति मन्धातारम् क्षैत्रपत्येष्वावतम् याभिर्विप्रम् प्रभरद्वाजमावतम् ताभिरूषु ऊतिभिरश्विनागतम्। चौदहवां मंत्र ओम याभिर्महामतिथिग्वम् कशोजुवम् दिवो दासम् शम्बरहत्य आवतम् याभिः पूर्भिद्येत्र सदस्युमावतम् ताभिरूषु ऊतिभिरश्विनागतम्। पन्द्रहवां मंत्र ओम याभिर्वम्रम् विपिपानमुपस्तुतम् कलिम् याभिर्वित्तजानिम् दुवस्यथः याभिर्व्यश्वमुत पृथिमावतम् ताभिरूषु ऊतिभिरश्विनागतम्। सोलहवां मंत्र ओम याभिर्नराशयवे याभिरत्रये याभिः पुरा मनवे गातुमीषथुः याभिः शारी राजतम् स्योमरश्मये ताभिरूषु ऊतिभिरश्विनागतम्। सत्रहवां मंत्र ओम याभिः पठर्वा जठरस्य मज्मनाग्निर्नादी देचित इद्धो अज्मन्ना याभिः शर्यातमवथो महाधने ताभिरूषु ऊतिभिरश्विनागतम्। अठारहवां मंत्र ओम याभिरंगिरो मनसा निरण्यथोग्रम् गच्छथो विवरे गो अर्णसः याभिर्मनुम् शूरमिषा समावतम् ताभिरूषु ऊतिभिरश्विनागतम्। उन्नीसवां मंत्र ओम याभिः पत्नीर्विमदाय नूहतु राघवा याभिररुणी रशिक्षतम् याभिः सुदास ऊहतु सुदेव्यम् ताभिरूषु ऊतिभिरश्विनागतम्। बीसवां मंत्र ओम याभिः शन्ताती भवतो ददाशुषे भुज्युम् याभिरवथो याभिरद्रिगुम् ओम्यावतीम् सुभरामृतस्तुभम् ताभिरूषु ऊतिभिरश्विनागतम्। इक्कीसवां मंत्र ओम याभिः कृशानुमसने दुवस्यथो जवे याभिर्यूनो अर्वन्तमावतम् मधुप्रियम् भरथो यत्सरभ्यस्ताभिरूषु ऊतिभिरश्विनागतम्। बाईसवां मंत्र ओम याभिर्नरम् गोषु युधम् ऋषाह्ये क्षेत्रस्य सातातनयस्य जिन्वथः याभिरथ अवथो याभिरर्वतस्ताभिरूषु ऊतिभिरश्विनागतम्। तेईसवां मंत्र ओम याभिः कुत्समार्जुनेयम् शतक्रतु प्रतुर्वीतिम् प्रचदभीतिमावतम् याभिर्ध्वसन्तिम् पुरुषन्तिमावतम् ताभिरूषु ऊतिभिरश्विनागतम्। चौबीसवां मंत्र ओम अप्नस्वतीमश्विना वाचमस्मे कृतम् नो दस्रा वृषणा मनीषाम् अद्यूत्येवसे निह्वयेवाम् वृधे च नो भवतम् वाजसातौ। पच्चीसवां मंत्र
ओम द्युभि रक्तुभि परिपातम अस्मा नरिष्टे भी रश्विना सौभगे भी तन्नो मित्रो वरुणो मामहंता मदिते सिंधो पृथिवी उत द्यौ।